प्रणतोऽस्मि नित्यं श्रीमद्भागवते द्वादशस्कन्धे अथ द्वादशोऽध्यायः। ॐ नमो भगवते वासुदेवाय। सूत उवाच नमो धर्माय महते नमः कृष्णाय वेदसे ब्राह्मणेभ्यो नमस्कृत्य धर्मान् वक्ष्ये सनातनान्। एतद्वः कथितं विप्रा विष्णोः सरितमद्भुतं भवद्भिर्यदहं पृष्टो नराणां पुरुषोचितम्। अत्र संकीर्तितः साक्षात् सर्वपापहरो हरि नारायणो ऋषिकेशो भगवान् सात्वतां पदे। अत्र ब्रह्मवरं गुह्यं जगतः प्रववाप्ययं ज्ञानं च तदुपाख्यानं प्रोक्तं विज्ञानसंयुतं। भक्तियोगः समाख्यातो वैराग्यं च तदाश्रयं पारीक्षितमुपाख्यानं नारदाख्यानमेव च। प्रायोपवेशो राजर्षिर्विप्रशापात् परीक्षितः सकुस्य भ्रमरसभस्य संवादस्य परीक्षितः सुखस्य भ्रमरसभस्य संवादस्य परीक्षितः योगधारणयोत्क्रान्ति संवादो नारदाजयो अवतारानुगीतं च सर्गप्राधानिको ग्रथः विदुरोद्धव संवादः क्षत्रिमैत्रेययोस्ततः पुराणसंहिता प्रश्नो महापुरुषसंस्थितिः तदा प्राकृतिकः सर्गः सप्तवैकृतिकाः सये ततो ब्रह्माण्डसम्भूतिर्वैराजः पुरुषो यदा कालस्य स्थूलसूक्ष्मस्य गतिः पद्मसमुद्भव भुव उद्धरणिं बोधिर्हिरण्याक्षवधो यथा ऊर्ध्वतिर्यगवाक्सर्गो रुद्रसर्गस्तथैव च अर्धनारी नरस्याथ यतः स्वायम्भुवो मनु सतरूपा च या स्त्रीणामाद्या प्रकृतिरुत्तमा सन्तानो धर्मपत्नीनां कर्दमस्य प्रजापतेः अवतारो भगवता कपिलस्य महात्मना देव उत्यास्य संवादः कपिलेन च धीमता नवब्रह्मसमुत्पत्तिर्दक्षयज्ञविनाशनं ध्रुवस्य चरितं पश्चादवृधो प्राचीनवर्षिणः नारदस्य च संवादस्ततः प्रैर्यप्रदं द्विजाः नावेस्तनोऽनुचरितं ऋषभस्य भरतस्य च द्वीपवर्षसमुद्राणां गिरिनद्यूपवर्णनं ज्योतिश्चक्रस्य संस्थानां पातालनरकस्थितिः दक्षजन्मप्रचेतोभ्यस्तत्पुत्रीणां च सन्ततिः यतो देवासुरनरान् तिर्यङ्नगखगादयः त्वाष्ट्रस्य जन्मनिधनं पुत्रयोस्तदितेर्द्विजाः दैत्येश्वरस्य चरितं प्रह्लादस्य महात्मनः मन्वन्तरानुकथनं गजेन्द्रस्य विमोक्षणं मन्वन्तरावतारास्य विष्णो हर्यशिरादयः कौर्मं धान्वन्तरं मात्स्यं वामनं च जगत्पदे क्षीरोदमदनं तदवत् अमृतार्थे दिवौकसाम् देवासुरमहायुद्धं राजवंशानुकीर्तनम् इक्ष्वाकुजन्म तद्वंशा सुदुम्नस्य महात्मनः इलोपाख्यानमन्त्रोक्तं तारोपाख्यानमेव च सूर्यवंशानुकथनं ससादाद्या नृगादयः सौकन्यं चादशर्यादे ककुत्थस्य च धीमतः खट्वाङ्गस्य च मान्धातुः सौभरेशधरस्य च रामस्य कौसलेन्द्रस्य चरितं किल्बिषापहम् निमेरङ्गपरित्यागो जनकानां च सम्भवः रामस्य भार्गवेन्द्रस्य निक्षत्रकर्णं भुव ऐलस्य सोमवंशस्य यजातिर्नहुषस्य च दौस्यन्तिर्वरदस्यापि शान्तनुस्तत्सुतस्य च यजातिर्ज्येष्ठपुत्रस्य यदुर्वंशोऽनुकीर्तितः यत्रावतीर्णो भगवान् कृष्णाख्यो जगदीश्वरः वसुदेवगृहे जन्म ततो वृद्धिस्य गोकुले तस्य कर्माण्यपाराणि कीर्तितान्यसुरद्विजः पूतनासुपयपानं सकटोच्चाटनं शिशोः तृणावर्तस्य निःशेषस्तथैव भगवत्सयोः धेनुकस्य च प्रातो प्रलम्बस्य च संख्ययः
गोपानां च परित्राणं दावाग्ने परिशर्वतः दमनं कालियस्याहिर्महाहिर्नन्दमोक्षणं व्रतचर्यादु कन्यानां यत्र तुष्टोच्युतो व्रतैः प्रसादो यज्ञपत्नीभ्यो विप्राणां चानुतापनं गोवर्धनोद्धारणं च शक्रस्य सुरभेरथ यज्ञाभिषेकं कृष्णस्य स्त्रिभिः क्रीडा च रात्रिषु संगचूडस्य दुर्बुद्धिर्बधोरिष्टस्य केशिनः अक्रूरागमनं वस्सात् प्रस्थानं रामकृष्णयोः प्रजस्त्रीणां विलापस्य मधुरालोकनं ददा गजमुष्टिकचाणूर कंसादीनां जयोपध मृतस्य नयनं सूनो पुनः सान्दीपनिर्गुरो मथुरायां निवसता यदुचक्रस्य यत्प्रियं कृतमुद्धवरामाभ्यां यूतेन हरिणा द्विजा जरासन्धसमानीत सैन्यस्य बहुशो वध घातनं यवनेन्द्रस्य कुशस्थल्या निवेशनम् आदानं पारिजातस्य सुधर्माया सुरालयात् रुक्मिण्याहरणं युद्धे प्रमथ्यद्विषते हरे हरस्य जृम्भणं युद्धे बाणस्य भुजकृन्दनं प्राग्ज्योतिषपदिं हत्वा कन्यानां हरणं जयद चैत्यपौण्ड्रकसाल्वानां दन्तवक्त्रस्य दुर्मते संवरो द्विविधः पीठो मूरपञ्चजनादय महात्म्यं जवदस्तेषां वाराणस्यास्य दानं भारावतरणं भूमे निमित्तीकृत्य पाण्डवान् विप्रशापापदेशेन संहारसकुलस्य च उद्धवस्य च संवादो वासुदेवस्य चाद्भुतः यत्रात्मविद्या ह्यखिला प्रोक्ता धर्मविनिर्णय ततो मर्त्यपरित्याग आत्मयोगानुभावद युगलक्षणवृत्तिः कलौ नृणामुपप्लव चतुर्विधः स प्रलय उत्पत्तिस्त्रिविधा ददा देहत्यागस्य राजर्षेर्विष्णुरातस्य धीमद शाखा प्रणयनं ऋषेर्मार्कण्डेयस्य सत्कदा महापुरुषविन्यास सूर्यस्य जगदात्मना इति जोक्तं द्विजश्रेष्ठा यत्पृष्टोऽहमिहास्मि वा लीलावतारकर्माणि कीर्तितानि सर्वशः पतितस्खलितस्सार्ध चुत्पाभाविवशो ब्रुवन् हरहे नम इत्युच्चैर्मुच्यते सर्वपादकात् संकीर्त्यमानो भगवानन्दः श्रुतानुभावो व्यसनं हि पुंसां प्रवेश्य चित्तं विधुनोत्यशेषं यथा तमोर्को भ्रमिवाति भात मृषा गिरस्ता यसते रसत्कथा न कथ्यते यद् भगवानदोक्षज तदेव सत्यं तदुहैव मङ्गलं तदेव पुण्यं भगवद्गुणोदयम् तदेव रम्यां रुचिरां नवं नवं तदेव सस्वन् मनसो महोत्सवं तदेव शोकार्णवशोषणं नृणां यदोत्तमश्लोकयशो नुगीयते न तद्वचस्तेऽत्र पदं हरिर्यशो जगद पवित्रं प्रगृहेणि तद्वाञ्छतीर्थं न तुहं ससेवितं यत्राच्युतस्तत्र हि साधभूमला सवाग्विसर्गो जनतागसंप्लवो यस्मिन् प्रतिश्लोकमवाद्यवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि शृण्वन्ति गायन्ति गृह्णन्ति साधव नैष्कर्म्यमप्याच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शाश्वतभद्रमीश्वरे नैर्भितं कर्म यदाप्यनुत्तमं यशस्त्रियामेव परिश्रमः परो वर्णाश्रमाचारतपश्रुतादिषु अविस्मृति श्रीधरपादपद्मयो क्षिणोत्यभद्राणि समं तनोति च सत्त्वस्य शुद्धिं परमात्मभक्तिं
ज्ञानं च विज्ञानविरागयुक्तम् अविस्मृति श्रीधरपादपद्मयोर्गुणानुवाद श्रवणादिविर्हरे अविस्मृति कृष्णपदारविन्दयो क्षिणोत्यवधिराणि समं तनोति च सत्त्वस्य शुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तं युजं दुजाग्र्या बत भूरिभागा यस्वत्यदात्मन्यखिलात्मभूतं नारायणं देवमदेवमेषा मजस्रभावा भजता विवेश्य अहं च संस्मारितात्मतत्त्वं श्रुतं पुरा मे परमर्षिवक्त्रात् प्रायोपवेशे नृपते परीक्षिता सदस्यर्षीणां महतां च शृण्वताम् एतद्वा कथितं विप्रा कथनीयोरुकर्मण माहात्म्यं वासुदेवस्य सर्वाशुभविनाशनम् एवं शृणुयन्नित्यं यामक्षणमनन्यदि श्रद्धावान् यो शृणुयात् पुनत्यात्मानमेव च द्वादश्यामेकादश्यां वा शृण्वन् आयुष्यवान् भवेत् पठत्यनश्नन् प्रयतस्ततो भवत्यपादके पुष्करे मधुरायां च गार्भत्यां यदात्मवान् उपोस्य संहितामेतां पठित्वा मुच्यते भयात् देवता मुनयः सिद्धा पितरो मनवो नृपा यच्छन्ति कामान् गृणत शृण्वतो यस्य कीर्तनात् ऋजो यजुंसि सामानि द्विजोधित्यानुविन्दते मधुकुल्या कृतकुल्या पयकुल्यास्य तत्फलं पुराणसंहितामेता मदित्तप्रयतो द्विज प्रोक्तं भगवता यत्तु तत्पदं परमं व्रजेत् विप्रोधित्याप्नुयात् प्राज्ञां राजन्यो दधिमे कलां वश्यो निधिपतित्वं च शूद्रशुद्धेतपादकात् कलिमल सम्मतिकालनोऽखिलेषु हरिरितरत्र न गीयते अवीक्ष्णं यः तु पुनर्भगवा न शेषमूर्तिः परिपठितोऽनुपदं कथाप्रसङ्गे तमहमजमनन्तमात्मतत्त्वं जगदुदयस्थितिसंयममात्मशक्तिं द्युपतिविरजसक्रशङ्कराद्यै दुरवसितस्तवमच्युतं नतोऽस्मि उपचितनवशक्तिविश्वात्मा न्युपरचितस्थिरजङ्गमालयाय भगवत उपलब्धिमात्रधाम्ने सुरऋषभाय नमः सनातनाय स्वसुखनिमृतचेता त्यदभ्युदस्तान्यभावो व्यजितरुचिरलीला कृष्टसारस्तदीयं व्यतनुत कृपयाय तत्पदेवं पुराणं तमखिलवृजिनगनं व्याससूनुं नतोऽस्मि। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे द्वादशस्कन्धार्धनिरूपणं नाम द्वादशोऽध्याय। हरे नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। गोविन्द नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। अब अंतिम अध्याय अथ दशोऽध्याय। सूत उवाच यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तनुवन्ति दिव्यैस्तवैर्वेदैः साङ्गपद
क्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिता तदेकतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः पृष्ठे भ्राम्यदमन्दमन्दरगिरि ग्रावाग्रकण्डो यना निद्रालोकमठा कृतेर्भगवत श्वासानिलापान्तु वा यत्संस्कारकला नुवर्तनवसात् वेलानिभेनाम्बसा यातायातमतन् धृतं जलनिधेर्नाद्यापि विश्राम्यते पुराणसंख्या सम्भूति मत्स्य वाच्य प्रयोजने दानं दानस्य माहात्म्यं पाठादेश्च निबोधत ब्राह्मं दशसहस्राणि पाद्मं पञ्चोनषष्टि च श्रीवैष्णवं त्रयोविंशत् चतुर्विंशतिशैवकं दशाष्टौ श्रीभागवतं नारदं पञ्चविंशति मार्कण्डं नववान्नं च दशपञ्चतदुःशतं चतुर्दश भविष्यं स्यात् तथा पञ्चशतानि च दशाष्टौ ब्रह्मवैवर्तं लिङ्गमेकादशैव तु चतुर्विंशतिवाराः मेकाशीतिसहस्रकं स्कान्दं शतं तथा चैकं वामनं दशकीर्तितं कौर्मं सप्तदशाख्यातं मात्स्यं तत्तु चतुर्दश एकोनविंशत्सौपर्णं ब्रह्माण्डं द्वादशैव तु एवं पुराणसन्दोह चतुर्लक्ष उदाहृतः तत्राष्टादशसहस्रं श्रीभागवतमिष्यते इदं भगवता पूर्वं ब्रह्मणेनाभिपङ्कजे सीताय भवभीताय कारुण्यात् सम्प्रकाशितम् आदिमध्यावसानेषु वैराग्याख्यानसंयुतं हरिलीलाकथा भ्राता मृदानन्दितसत्सुरं सर्ववेदान्तसारं यद् ब्रह्मात्मैकत्वलक्षणं वस्त्वद्वितीयं तन्निष्ठं कैवल्यैकप्रयोजनं पौष्ट्रपद्यां पौर्णमास्यां हेमसिंहसमन्वितं ददाति यो भागवतं स याति परमां गतिं राजन्ते तावदन्यानि पुराणानि सतां गणे यावन्न दृश्यते साक्षात् श्रीमद्भागवतं परं सर्ववेदान्तसारं हि श्रीभागवतमिष्यते तद्रसामृततृप्तस्य नान्यत्र स्याद्रतिः क्वचित् निम्नगानां यथा गङ्गा देवानाम् अच्युतो यथा वैष्णवानां यथा शम्भो पुराणानामिदं ददा क्षेत्राणां चैव सर्वेषां यथा कासेयनुत्तमा तदा पुराणप्रातानां श्रीमद्भागवतं द्विजाः श्रीमद्भागवतं पुराणममलं यद् वैष्णवानां प्रियम् यस्मिन् पारमहंसमेकममलं ज्ञानं परं गीयते तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तशृण्वन् विपठन् विचारणपरो भक्त्या विमुच्येन्नरः कस्मै हेन विभासितोऽयमतुलो ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यता तच्छुद्धं विमलं विशोकममृतं
सत्यं परं धीमहि नमस्तस्मै भगवते वासुदेवाय साक्षिणे यैदं कृपया कस्मै व्याचचक्षे मुमुक्षवे योगीन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसार सर्पद्रष्टं यो विष्णुरातममुच्यते भवे भवे यथा भक्ति पादयोस्तव जायते तथा कुरुस्व देवेश नातस्त्वं नो यतः प्रभो भवे भवे यथा भक्ति पादयोस्तव जायते तथा कुरुस्व देवेश नातस्त्वं नो यतः प्रभो नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः स्तं नमामि हरिं परं नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः स्तं नमामि हरिं परं। सबैले हजुरहरूले पनि एक एक चोटि यहाँबाट हामीले भन्छौँ, हजुरहरूले भनेपछि यो अन्तिम श्लोक भवे भवे यथा भक्ति पादयोस्तव जायते तव जायते तथा कुरुस्व देवेश तथा कुरुस्व देवेश नाथस्त्वं नो यतः प्रभो नाथस्त्वं नो यतः प्रभो नाम संकीर्तनं यस्य नाम संकीर्तनं यस्य सर्वपापप्रणाशनं सर्वपापप्रणाशनं प्रणामो दुःखशमनः प्रणामो दुःखशमनः स्तं नमामि हरिं परं। स्तं नमामि। जय जय श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्र्यां पारमहंसां संहितायां द्वादशस्कन्धे त्रयोदशोऽध्याय त्वदीयं वस्तु गोविन्द तुभ्यमेव समर्पये तेन त्वदङ्घ्रिकमले रतिं मे यच्च शाश्वतीं यदक्षरपदभ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोस्तुते विसर्गबिन्दुमात्राणि कंद भगवान को जय हो जय आवाहित स्थापित पूजित देवी देवताओं को जय हो गोरक्षनाथ भगवान को जय हो श्री गोरक्षनाथ भगवान को जय हो गोरख काली महारानी को जय हो श्री कृष्णा गंडकी महारानी को जय हो श्री दामोदर कुंड को जय हो श्री नारायण भगवान को जय हो श्री सालग्राम भगवान को जय हो श्री नारायणी महारानी को जय हो श्री सीतप्रभा महारानी को जय हो तीर्थमयी नेपाल जननी को जय हो जगत जननी गौ माता को जय हो पशुपतिनाथ भगवान को जय हो परम सनातन धर्म को जय हो परम वैदिक सत्य सनातन हिंदू राष्ट्र नेपाल को परम वैदिक सत्य सनातन हिंदू राष्ट्र नेपाल को परम वैदिक सत्य सनातन हिंदू राष्ट्र नेपाल को जय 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 श्रीमन्नारायण। अब